स्तन्त्वा सिञ्चामि यजसा प्रजामायुर्धनं च बृहस्पति प्रसूतो यजमान इहमायतु। नर्य प्रजां मे गोपाय अमृतत्वाय देवसे जातां जनिष्यमानां च अमृते सत्ये प्रतिष्ठिताम् अथर्वपितुं मे गोपाय रतमन्नमिहाविषे अदध्यायो स्थिततनो अभिषन्नः कृतं गुणो चतुर्मुख्यवतो मे गोपाय विपादो वेदतत्परः अष्टादशास्यैहाग्ने एतैकतभा आतजाः सप्रतिसभां मे गोपाय गोविंदा गोविंदा सप्रतिसभां मे गोपाय ये च सद्या आसभासदः तामिन्द्रियामतः कुरु सर्वमायुर्पासताम् द्रविणोदा द्रविणशस्त्रस्य द्रविणोदासनरस्य प्रियं सतो द्रविणोदा वीरवते विषण्णो द्रविणोदा रासतां दीर्घमायुः सविता पश्चात्ता आसविता पुरास्ता आसवितोत्तरात्ता आसविता धरात्ता आतो सवितानुसवतो सर्वतातिं सवितानो रासतां दीर्घमायुः नवो नवो भवति जायमानोऽह्नां केतुर्षतामेत्यग्रे भागं देवेभ्यो विददात्य यन्प्रचन्द्रमास्ति विददीर्घमायुः विद्यन्नया पतन्तेत विद्योर्भरन्ते मे आप्या काम्यानि जनिष्ठो अपो नर्यस्सुजातप्रोर्वसीतिरतदीर्घमायुः शतं जीव शरदो वर्धमानः शतं हेमन्तां शतमुपसन्तां शतमिन्द्राग्नी सविता बृहस्पति शतायुषाः विषेमं पुनर्दुः अष्टो देवा वसवः सोम्यासश्चिदस्रो देवेरजरास्रविष्टाः ते यज्ञं पादसंवत्सरेण अमृतविस्वस्ति हिरण्यरूपस्य हिरण्यसन्दृगपान्नपात्सेत हिरण्यवर्णः हिरण्यगात्पर्योर्निषद्या हिरण्यगादत्यन्नमस्मै हृद्यावत्सोमं सुनियामवाजमानो मन्त्रं शरदेहोपयातं येषो नवत्वं मधुघोष्वन्तरा भूतांसो अस्मिनो तापमत्राः आहारशनिवारिन्द्वादनरागाः पुरन्नवा सर्वाङ्गसर्वन्ते चक्षुः देविदम् आर्यमनं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुं सरस्वतीगुं